वज्जातवेदो लक्ष्मीमनवगामिनीं यस्यामिरण्यं विन्देयं गामजमं पुरुषानमश्वपूर्वामृतमदयामस्तिनादप्रबोधिनीं श्रियं देवीमुपब्बये श्रीरमादेवीर्जुषनामकां सुस्मिरामिरण्यप्रागरमारदाज्वलन्तीं दृप्तां दर्वयन्तीं परमेशीरां पद्मवर्णां तामिहोपभये श्रियं चन्द्रान् प्रभासान् यशजाज्वलन्तीं श्रियमलोकरविदुष्टावतारं तां पद्मनेमिं शरणमहं प्रपद्य लक्ष्मीर्मेनश्च नाम तवामृणे आदित्यवर्णे तपसोरिजातो वनस्पतिवृक्षोर्बिल्वतस्य फलानि लवसानुदन्तो मायान्तरयश्च मह्य लक्ष्मी उपैकुमां देवसगाचिरदिश्चामणिना सह प्राजर्वोदस्विराष्ट्रेऽस्मिन् गिरिं वृद्धिं ददातु मे गर्भिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अबोधिम समृद्धिं च सर्वां जीर्णविग्रहारगन्धद्वारां दुरादर्शां नित्यपुष्टां करेषिणीम् ईश्वरीं सर्वभूतानां दानयोपवै श्रियं मनसः काममागोदिमहाजः सत्यमसीमहि पशूनां रूपमन्नस्यामहि श्रेतां यथा कर्दमेन प्रजाभूममयि सम्भवकर्दमश्रियं वाशयमे कूले मातरं पद्ममालिनीम् आपस्त्रजन्नुस्निग्नाने जगलितावसमगृहे निजदेवी मातरं श्रियं वाशयमे कुल्यार्जनां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रामिरणमयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यक्रणीं यष्टिं सुवर्णां हेममालिनीं सूर्यामिरणमयीं लक्ष्मीं जातवेदोमावह तान्मावज्जातवेदो लक्ष्मीमनवगामिनीं यस्यामिरण्यं प्रभोदिं गावो दक्षश्वानमिन्देयं पुरुषानः यश्रुतिः प्रीतो भूत्वा जुर्यादद्यमनमहं श्रीयः पञ्चरसर्जञ्च श्रीकामः सततं ओं महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीं प्रचोदयात् ओं ह्रीं श्रीं क्लीं महालक्ष्मी नमः अभिषेकस्नानं समर्पयामि अभिषेकस्नानान्ते शुद्धोदकस्नानं समर्पयामि।